श्रीगोलुकवचम् अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेतांबरधरं शान्तं प्रणमामि मुहुर्मुहुः। न्यायदं भूमिपं दिव्यं श्वेतवाजिषुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं। न्यायदह मे शिरः पातु ललाटं भूमिपालकः। कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः। जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः। मुखं पातु जगद्वन्द्यः कण्ठं पातु सुलोचनः। भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः। स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः। नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः। कटिं मे सिद्धिदः पातु उरु मे लोकपालकः। जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः। सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः। य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम्। आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा। अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेतांबरधरं शान्तं प्रणमामि मुहुर्मुहुः। न्यायदं भूमिपं दिव्यं श्वेतवाजिषुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं। न्यायदह मे शिरः पातु ललाटं भूमिपालकः। कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः। जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः। मुखं पातु जगद्वन्द्यः कण्ठं पातु सुलोचनः। भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः। स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः। नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः। कटिं मे सिद्धिदः पातु उरु मे लोकपालकः। जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः। सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः। य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम्। आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा। अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेतांबरधरं शान्तं प्रणमामि मुहुर्मुहुः। न्यायदं भूमिपं दिव्यं श्वेतवाजिषुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं। न्यायदह मे शिरः पातु ललाटं भूमिपालकः। कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः। जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः। मुखं पातु जगद्वन्द्यः कण्ठं पातु सुलोचनः। भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः। स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः। नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः। कटिं मे सिद्धिदः पातु उरु मे लोकपालकः। जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः। सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः। य इदं कवचं दिव्यं सर्वारिष्टविनाशनं
भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेताम्बरधरं शान्तं प्रणमामि मुहुर्मुहुः न्यायदं भूमिपं दिव्यं श्वेतवाजिषुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं न्यायदः मे शिरः पातु ललाटं भूमिपालकः कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः मुखं पातु जगद्वन्द्यः कंठं पातु सुलोचनः भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः कटिं मे सिद्धिदः पातु उरु मे लोकपालकः जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेताम्बरधरं शान्तं प्रणमामि मुहुर्मुहुः न्यायदं भूमिपं दिव्यं श्वेतवाजिषुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं न्यायदः मे शिरः पातु ललाटं भूमिपालकः कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः मुखं पातु जगद्वन्द्यः कंठं पातु सुलोचनः भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः कटिं मे सिद्धिदः पातु उरु मे लोकपालकः जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेताम्बरधरं शान्तं प्रणमामि मुहुर्मुहुः न्यायदं भूमिपं दिव्यं श्वेतवाजिषुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं न्यायदः मे शिरः पातु ललाटं भूमिपालकः कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः मुखं पातु जगद्वन्द्यः कंठं पातु सुलोचनः भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः नाभिं मे दुष्टदमनः
मध्यम पातु सुखप्रदः कटिं मे सिद्धिदः पातु उरु मे लोकपालकः जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेताम्बरधरं शान्तं प्रणमामि मुहुर्मुहुः न्यायदं भूमिपं दिव्यं श्वेतवाजिसुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं न्यायदः मे शिरः पातु ललाटं भूमिपालकः कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः मुखं पातु जगद्वन्द्यः कण्ठं पातु सुलोचनः भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः कटिं मे सिद्धिदः पातु उरु मे लोकपालकः जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेताम्बरधरं शान्तं प्रणमामि मुहुर्मुहुः न्यायदं भूमिपं दिव्यं श्वेतवाजिसुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं न्यायदः मे शिरः पातु ललाटं भूमिपालकः कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः जिह्वां मे पातु सर्वज्ञः नाशां चैव कृपानिधिः मुखं पातु जगद्वन्द्यः कण्ठं पातु सुलोचनः भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः कटिं मे सिद्धिदः पातु उरु मे लोकपालकः जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा अभीष्टफलदं देवं राजराजेश्वरं विभुं श्वेताम्बरधरं शान्तं प्रणमामि मुहुर्मुहुः न्यायदं भूमिपं दिव्यं श्वेतवाजिसुशोभितं झालेन्द्रतनयं पूज्यं वन्दे गोलुं प्रभुं शुभं न्यायदः मे शिरः पातु ललाटं भूमिपालकः कर्णौ मे भयहारी च नेत्रे मे भीष्टदायकः जिह्वां मे पातु सर्वज्ञः
नाशां चैव कृपानिधिः मुखं पातु जगद्वन्द्यः कंठं पातु सुलोचनः भुजौ पातु नृपश्रेष्ठः करौ पातु शुभप्रदः स्तनौ मे पातु धर्मज्ञः कुक्षिं च शुभलक्षणः नाभिं मे दुष्टदमनः मध्यं पातु सुखप्रदः कटिं मे सिद्धिदः पातु उरु मे लोकपालकः जानुजङ्घे नरेन्द्रस्तु पादौ मे क्षेत्रपालकः सर्वाण्यङ्गानि चान्यानि रक्षेन्मे गौरभैरवः य इदं कवचं दिव्यं सर्वारिष्टविनाशनं भयदुःखविपत्तीनां नाशनं सर्वसौख्यदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् आयुरारोग्यदं पुण्यं सर्वसौभाग्यवर्धनं कवचं देवदेवस्य राजराजेश्वरस्य च लिखितं श्रद्धया भक्त्या चन्द्रशेखरशास्त्रिणा।